ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषुः शिवतमा शिवं बभूव ते धनुः। शिवा शरव्या या तव तया नो रुद्रमृडय। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवासन्तमया गिरिसन्ता विशाकसि। यामिषुं गिरिसन्तहस्ते एभिवर्ष्यस्तवे। शिवां गिरित्रतां कुरु माहिंसिः पुरुषं जगत्। शिवेन वचसा त्वा गिरिसाच्च वदामसि। यदा नः सर्वमिज्जगत् यक्ष्मगुं सुमना असत्। अत्यवोचदधिवक्त्रात् प्रथमो दैव्यो विषक्। अहीगश्च सर्वा आञ्जम्बयन् सर्वा आंश्च यातु धान्यः। असूयस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षु श्रिता सहस्रशो वैशागुं हेड ईमहे। असौ यो वसत्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टोन्मृडयाति नः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अतो ये अस्य सत्त्वानोऽहं तेभ्योऽकरं नमः। प्रमुञ्चदन्वनस्त्वमुभयोरार्नियोज्यां। याश्च ते हस्त इषवः पराता भगवो वपा। अवतत्य धनुस्त्वगुं सहस्राक्षस तेषु ते। निशीर्य शल्यानामुखाशिवो नः सुमना भव। विद्यं धनुः कपर्दिनो विशल्यो वानवागुं हुत। अनेशन्नस्येषव आभुरस्य निषङ्गतिः। या ते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः। तयस्मान् विस्त्वतस्त्वमयक्ष्मया परिद्भुजा। नमस्ते अस्त्वायुधाय तथाय धृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मन्वृणक्तु विश्वतः। अथो य इषुधस्तवा अस्मन्निदेहितं। श्रीशम्भवे नमः।